મારું નામ રાવલિયા સિયા કશોરભાઈ. હું બાળવાટિકામાં અભ્યાસ કરું છું. આજે હું ગીતાજીના 12મા અધ્યાય 1 થી 10 ના શ્લોક બોલીશ. એવં સતતયુક્તાયે ભક્તાત્માં પર્યુપાસતે યે ચ ભિક્ષ અવ્યક્તં તેષાં કે યોગવિત્તમા મય્યાવેશ્ય મનો યમાં નિત્યયુક્તા ઉપાસતે શ્રદ્ધયા પરયા ઉપ્યતાઃ તે મે યુક્તતમાહમતાઃ ये तुक्षम निर्देश्यम अव्यक्तम पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थं अचलं ध्रुवं सन्नियम्यं इन्द्रियग्रामं सर्वत्र समबुद्धय ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः ते सदिग्रह तेषाम् अव्यक्तसक्तचेतसम् अव्यक्ता हि गतिः दुःखं देहवद्भिः अवाप्यते ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येव योगेन मां ध्यायन्तः उपासते तेषाम् अहं समृद्धता मृत्यु संसारसागरात् भवामि न चिरात् पाठ मयि आवेशितचेतसां मयि एव मनः आधत्स्व मयि बुद्धिं निवेशय निवस्यति मयि एव अतः ऊर्ध्वं न संशयः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मां च आप्तुं धनञ्जय अभ्यासे अपि असमर्थः असि मत्कर्म परमः भो मदर्थम् अपि सर्वाणि कुर्वन् सिद्धिम् अवाप्स्यसि.